देहि यशो देहि जुषो देहि देवी लोकयलोकामस्थानं दोदयम्बिके रूपं देहि जयं देहि यशो देहि जुषो देहि पत्नी मनोरमां देहि मनोवृत्तानुसारिणे कारिणीं दुर्गसंसार सर्वस्य गुणोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठे नरः साधु सप्तशते संख्यावर्णाप्नोति सम्पदम् ॐ अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुशुभछन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थं सप्तशते पाठाङ्गत्वेन जपे विनियोगः ॐ नमः चण्डिकायै मार्कण्डेय उवाच ॐ विशुद्धज्ञानदेहाय त्रिवेदे देवचक्षुषे श्रेयोप्राप्तिनिमित्ताय निवासोपाधिधारिणे सर्वमेतद्विजानीयं मन्त्राणामविकीलकम् स्वभिक्षेमो आप्नोति सततं च प्रतत्परः सिद्ध्यन्तुचाटनादेन वस्तूनि सकलान्यपि एतेन सुभतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जपेन सिद्धे च सर्वमुच्चारणादिकम् समग्राणि विसिद्ध्यन्ति लोकशङ्काविमामरः विद्वान् मन्त्रयामास सर्वमेवमिदं शुभम् स्तोत्रं वैदण्डिकाय स्तोत्रस्य गुप्तं जगारसः समाप्तेन च पुण्यस्य ताम्यधावन्नियन्त्रणाम् स्वभिक्षेमो आप्नोति सर्वमेवं न संशयः कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहितः यदा ते प्रतिगृह्णाति नान्यदर्शा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलाभिधायेन नित्यं जपति सद्गुणम् स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः न चैवामृतस्य भयं पापी अजायते नामविद्योपशं याते मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुरुवेद न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादे अद्यन्त्य दर्शते नरनाजने यो सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम् अनैसोजप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरक्षकैः भवत्येव समग्रामे तदा प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परो मोक्षः सूयते स्वानकिञ्जनैः ॐ श्रीमहिषासुरमर्दने स्तोत्रम् आयुर्गन्धे